अत्यन्तं सुलभम् इति वयं जानीमः। परन्तु शास्त्रग्रन्थेषु एषा संस्कृतभाषा भिन्नया शैल्या एव प्रयुज्यते। सा एव शैली नव्यन्यायशैली इति पदेन कथ्यते। कदाचित् एतादृशनव्यन्यायशैल्याः अध्ययनाभावात् शास्त्रग्रन्थाः कठिनाः सन्ति इति अस्माकं कृते भाति, अथवा तादृशप्रौढग्रन्थानाम् अध्ययनात् केचन विमुखाः अपि भवन्ति। अतः एतादृशसमस्यायाः परिहारार्थं व्योमसंस्थाद्वारा नव्यन्यायशैल्याः अध्ययनवर्गः एकः चाल्यते। अस्मिन् वर्गे नव्यन्यायशास्त्रस्य पारिभाषिकपदानां परिचयः कार्यते, अवच्छेदकावच्छिन्नघटितवाक्यानि कथं कर्तव्यानि इत्यादि पाठ्यते, प्रत्योग्यनियोगिभावः, आधाराधेयभावः, अवच्छेदकसम्बन्धः, अवच्छेदकधर्मः इत्यादयः बहवः विषयाः पाठ्यन्ते। अतः सर्वे संस्कृताभिमानिनः एनं वर्गं प्रविशन्तु, एनं वर्गं प्रविश्य अस्य वर्गस्य उपयोगं प्राप्नुवन्तु इति प्रार्थयामि। धन्यवादाः।